प्रियाः श्रोतृवृन्दाः, भवतां समेषाम् एतस्मिन् प्रियङ्करे ज्ञानसंवलिते च संस्कृत साप्ताहिकीति कार्यक्रमे अहं पुनीत त्रिपाठी कार्यक्रमस्य उद्घोषकः नमस्करोमि प्रणमामि च। अयि सुरभारती पंडिताः, यथा कार्यक्रमस्य शोभा ज्ञानेन सहैव मनोरञ्जनेन एव भवति, तथैव एतस्मिन् कार्यक्रमेऽपि संस्कृत जगता सम्बद्धानि ज्ञानानि मनोरञ्जनानि च संकलय्य आगतोऽहम्। तर्हि शृण्वन्तु कार्यक्रमस्यास्य शोभावर्धमानं सुभाषितप्रभागम्, यः श्रावयति निधिः तिवारी। न हि कश्चित् विजानाति किं कस्य शो भविष्यति, अतः श्वः करणीयानि कुर्यादद्वैव बुद्धिमान्। अर्थात कल क्या होगा यह कोई नहीं जानता है, इसलिए कल के करने योग्य कार्य को आज कर लेने वाला ही बुद्धिमान कहा जाता है। श्रोतारः, प्रसंगेन विना कस्यचिदपि विषयस्य अवगमनं क्लिष्टं भवति। एतदर्थं प्रसंगविषयस्य महत्वपूर्ण भागो अस्मिन् प्रसंगानुभागे अपि भवद्भिः श्रूयन्ते। अनुभागोऽयं गायति नरेन्द्रदत्त सेमवालः। अंगं हरे पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अंगीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गल देवताया। धन्यवादः भवते। श्रोतारः, सम्प्रति आगतः ज्ञानविज्ञानक्रमः। एतस्मिन् प्रभागे भवतां समेषां जिज्ञासवः पल्लविताः अथ च प्रेरणाः परिपोषिताः भवति। तावद्ध्यानेन शृण्वन्तु। अस्मिन् क्रमे साक्षात्काराय उपस्थिताः वर्तन्ते साहित्याकादमी युवपुरस्कारेण अखिल भारतीय संस्कृत साहित्य सम्मेलनस्य च संस्कृतभूषण सम्मानेन अलङ्कृताः युवविद्वांसः डॉक्टर मधुसूदन मिश्रवर्याः। तैः सह संवादं करोति डॉक्टर युवराज भट्टराई। शृण्वन्तु तावत्। नमो नमः। अद्य अस्माभिः साकं सम्भाषणार्थम् उपस्थितः अस्ति ऐषमः साहित्य अकादमी युवा पुरस्कारेण पुरस्कृतः अखिल भारतीय संस्कृत साहित्य सम्मेलनस्य च संस्कृत भूषण सम्मानेन च सभाजितः युव विद्वान् मधुसूदन मिश्रवर्यः। असौ जम्वां श्रीमाता वैष्णोदेवी गुरुकुले व्याकरण शास्त्रस्य अध्यापनं करोति। निजलेखन्याः सारस्वत साधनाभिश्च संस्कृत मातरं सुतरां सेवते। मधुसूदन वर्य, स्वागतं भवते अस्मिन् साक्षात्कार कार्यक्रमे। नमो नमः भवद्भ्यः श्रोतृवर्गेभ्यश्च नितरां प्रीतोऽस्मि भवतां सत्कारेण। मान्य महोदयः, एषः संस्कृत जगते हर्षस्य विषयः यद् भवान् खलु ऐषमः साहित्य अकादमी युव पुरस्कारेण सभाज्यते। एतदर्थं भवान् अतितरां वर्धाप्यते अस्मत्पक्षतः। कथमनुभवति सम्मान प्राप्त्यवसरे भवान् कियत् उत्साहो वर्तते भवन् मानसे संस्कृत सेवायै? वर्धापनार्थं धन्यवादाः भवद्भ्यः, किन्तु एषः सम्मानः मम व्यक्तिगतः नास्ति। एतत्तु वस्तुतः संस्कृतमातुः सम्मानः अस्ति। अतः अहं त्वदीयं वस्तु गोविन्द तुभ्यमेव समर्पये इति भावनया एतं सम्मानं देववाण्यै संस्कृतमात्रे सादरं समर्पयामि। इदं न मम इति, किन्तु एतद् वक्तुम् इच्छामि यद् एतैः सम्मानैः विदुषाम् उत्साहः संस्कृतसेवायै इतोऽपि वर्धते। अपि च इदानीम् अस्माकं दायित्वं
तत्त्वम् अपि वर्धमानम् अस्ति यत् संस्कृतप्रेमिणां जिज्ञासूनां छात्राणां च उत्साहवर्धनं कृत्वा तेषाम् उचितं मार्गदर्शनं कर्तुं शक्नुयाम। भूरि भूरि शोभनं प्रतिपादितं भवता। महोदय, भवद्रचितः सुदर्शन विजय ग्रन्थः पुरस्कार प्राप्तेरनन्तरं संस्कृत जगति प्रसिद्ध्यतितराम्। किमस्ति अस्य ग्रन्थस्य वैशिष्ट्यम्? अपि च भवान् पद्यग्रन्थानपि लिखति वा? कृपया श्रोतृजनेभ्यः संक्षिप्य प्रतिपाद्यताम्। सुष्ठु प्रश्नः उत्थापितः भवता। मान्यवर, सुदर्शन विजयम् गद्यात्मकं काव्यम् अस्ति। गद्यम् कवीनां निकषं वदन्ति। साम्प्रतिके काले गद्यकाव्यस्य लेखकाः न्यूनाः सन्ति। अहं साहित्याकादम्याः गतानां 12 वर्षाणां युवपुरस्काराणां सूचीं पश्यन्नासम्, किन्तु तत्र कोऽपि गद्यलेखकः पुरस्कृतः न दृश्यते। अतः मन्ये प्रायः यूनां रुचिः पद्यकाव्यलेखने अधिका भवति। मया विरचितं सुदर्शन विजय ग्रन्थं प्रायः सर्वैः विद्वद्वर्यैः ऊरीकृतं प्रशंसितं च। अस्मिन् ग्रन्थे अयोध्या निवासिनः राज्ञः ध्रुवसन्धेः पुत्रस्य सुदर्शनस्य जीवनचरित्रं वर्णितं वर्तते। अपि च पद्यकाव्यलेखनस्यापि प्रयत्नं करोमि। तत्र बह्व्यः कविताः मया लेखिताः सन्ति। तासु इदं भारतं भातु देशेषु नित्यं न कस्य भारतं प्रियं नमो नमस्ते मधुसूदनाय इत्यादयः जनैः बहुधा प्रशंसितम्। अहो दिव्यं, नमो नमस्ते मधुसूदनाय। मिश्र महोदय, भवान् वैयाकरणः। अहं ज्ञातुमिहे यत् संस्कृतस्य वैज्ञानिकता प्रतिपादने पाणिनीय अष्टाध्याय्याः समुल्लेखः सर्वैः भाषा कोविदैः विधीयते। किमस्ति एतद्विषये भवताम् अभिमतम्? कृपया उच्यताम्। अथ च कास्ति तत्र वैज्ञानिकता? साधु महाभाग, शोभनोऽयं प्रश्नः। इदं पाणिनीयं व्याकरणं 14 माहेश्वर सूत्राणि आधारीकृत्य निर्मितं वर्तते। अस्य पाणिनीय व्याकरण ग्रन्थस्य नाम अष्टाध्यायी इति वर्तते। अस्मिन् प्रायः 4000 सूत्राणि सन्ति। एतेषु एव 4000 सूत्रेषु संस्कृत जगतः सर्वेऽपि लौकिकाः वैदिकाः शब्दाः सिद्धाः भवन्ति। इत्थम् इदं पाणिनीयं व्याकरणं लघुभूतं सदपि अत्यन्तं विशालं प्रतीयते। अत्र 2000 धातूनाम् उल्लेखः वर्तते। धातवः एव समेषां शब्दानां मूलं सन्ति। एकेनैव धातुना असंख्याः शब्दाः सिद्धाः भवितुमर्हन्ति। यथा एकस्य भूधातोः भुवादिगणे एव वैकल्पिकरूपाणि स्वीकृत्य शताधिकरूपाणि सिद्ध्यन्ति। पुनः तस्यैव ण्यन्त सन्नन्त ञङन्त ञङ्लुगन्तादिषु शतं रूपाणि प्रायः सिद्ध्यन्ति। तत्पश्चात् विविधैः उपसर्गैः साकमपि तेषां प्रयोगः भवति। तत्रापि क्वचन आत्मनेपद परस्मैपदादिभेदाः दरीदृश्यन्ते। पुनः णुवुल् त्रिच् शत्रि शानत् क्तवतु अच् अण् ठक् ठञ् इत्यादिभिः शताधिकप्रत्ययैः तेषां प्रातिपदिकशब्दानां सिद्धिः भवति। तत्र एकस्यैव प्रातिपदिकस्य स्वादिविभक्तिभिः न्यूनातिन्यूनं 25 रूपाणि सिद्ध्यन्ति। अस्य व्याकरणस्य अलौकिकत्वं वैज्ञानिकत्वं च दृष्ट्वैव शेषावतारः महर्षिः पतञ्जलिः महाभाष्यग्रन्थे प्राह अत्र वर्णेनाप्यनर्थकेन नहि भाव्यं किं पुनर्यता सूत्रेण। अस्य वैज्ञानिकतां पाश्चात्यभाषाविदः अपि न्यक्कर्तुं समर्थाः न अभवन्। महोदय, अस्याः भाषायाः व्याकरणस्य वैज्ञानिकत्वं दृष्ट्वैव वैज्ञानिकैः उच्यते यत् संगणके अस्याः भाषायाः समुचितः प्रयोगः कर्तुं शक्यः। अत्र विस्तृतम् अपि वाक्यं संक्षेपेण प्रस्तोतुं शक्यते। एवं प्रत्येकं वर्णस्य उच्चारणस्थानमपि निश्चितम् अस्ति। अत एव विश्वस्य कस्मिन्नपि भागे जनानाम् उच्चारणे अस्यां भाषायां शब्दानां परिवर्तनं न दृश्यते। सत्यमाह भवान्। मान्य महोदय, सम्प्रति संस्कृत समाजे एतदामान्यते यत् आधुनिकोऽयं देशस्य अमृतकालः भारतं संस्कृतकालं प्रति नेष्यति। संस्कृतलेखकत्वेन अस्मिन् अमृतकाले संस्कृतकालयुतं भारतं कथं भवेद् इति विचारयति भवान्? श्रीमन्, समुचितोऽयं प्रश्नः। वस्तुतः संस्कृतकालयुते भारते संस्कृतं जनभाषा भवतु, सर्वेषु विभागेषु कार्यालयेषु च संस्कृतव्यवहारः भवेत् इति अहं भावये। अस्माकं प्रधानमन्त्रिवर्याणाम् अपि संस्कृतस्य संवर्धने जनभाषाकरणे च सर्वैः विशेषः आग्रहः वर्तते।
तस्य प्रत्येकस्मिन् व्याख्याने संस्कृतसूक्तीनां प्रयोगः प्रायः भवत्येव। उच्यते यद् राज्ञः भोजस्य आदेशः आसीत् यत् तस्य राज्ये सर्वे संस्कृतेन व्यवहरेयुः, तथैव अद्यापि भवितव्यम्। तेन संस्कृताधीना भारतीया संस्कृतिः समेषां कल्याणाय, दुष्कर्म विनाशाय, सद्धर्म पालनाय च भविष्यति। शोभनमुक्तं महोदय। मिश्र महोदय, साम्प्रतिके समये यदा विद्यालयेषु विश्वविद्यालयेषु च नैके आकर्षकाः आधुनिकाः विज्ञानविषयाः च छात्रेभ्यः अध्ययनार्थं विकल्पत्वेन उपलब्धाः सन्ति, तर्हि छात्राः किमर्थं संस्कृतमेव पठेयुः? संस्कृतभाषा विज्ञत्वेन किमत्र भवतां मन्तव्यम्? अतीव सामयिकः प्रश्नोऽयं वर्तते। श्रीमन्तः, उच्यते यत् भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। संस्कृतम् अस्माकं मूलम्, छिन्ने मूले नैव वृक्षो न शाखा इति धिया मूलं यत्नेन संरक्षेत्। संस्कृते सर्वविधं ज्ञानं प्रतिष्ठितं वर्तते। तत्र शस्त्र, शास्त्रेतिहास, भूगोल, आयुर्वेद, संगीत, नाट्यादीनां च शिक्षणं बाल्यादेव प्रदीयते। चिकित्साक्षेत्रे अद्यापि चरक शुश्रुतादि संहिताः स्वीक्रियन्ते। भारद्वाज विमान शास्त्रम् यद्यपि अद्य लुप्तप्रायम् तथापि सर्वैः तद्विज्ञायते एव। अतः सर्वज्ञानमयम् संस्कृतम् छात्रैः अवश्यम् पठितव्यम्, पठनाय प्रेरयितव्यम् च। शोभनम्। मान्य महोदय, संस्कृतं विश्वस्य सर्वप्राचीना सत्यपि चिरनवीना भाषा प्रतिपाद्यते, यत्र साहित्य, तर्क, व्याकरण, दर्शन, विज्ञान, योग, गणित, आयुर्वेद, खगोल भूगोल सहिताः नैके बौद्धिक विषयाः पूर्वतः एव वर्तन्ते। किमर्थम् एते विषयाः सम्प्रति छात्रेभ्यः तावत् न रुचिकराः आभान्ति? किं विधेयं संस्कृतजगता एतेषां पुनः प्रतिष्ठापनाय? सत्यम् आह भवान् कविवर्य। अस्मिन् विषये संस्कृतज्ञाः सर्वकारश्च इत्युभावेव कर्मशून्याः सन्ति। संस्कृतक्षेत्रे यत् कार्यं क्रियमाणम् अस्ति तस्य वर्धनाय इतोपि परिश्रमः आवश्यकः अस्ति। अस्मिन् वर्षे केन्द्रीय संस्कृत विश्वविद्यालये संस्कृताध्ययनाय 26 देशेभ्यः 8200 आवेदनानि पूरितानि सन्ति, किन्तु एतानि आवेदनानि भारतीयानाम् अपि वर्धनीयानि। अतः संस्कृतस्य महत्त्वं क्रमशः वर्धमानं वर्तते इति आह्लादकरः विषयः अस्मभ्यम्। संस्कृत विद्यालयेषु विश्वविद्यालयेषु च अध्यापकाः न्यूनाः सन्ति, तत्र सर्वकारः अवधानं न ददाति। एवं अध्यापकाभावे रोजगाराभावे च छात्राणाम् उपेक्षा बुद्धिः वर्तते संस्कृतं प्रति। तत्र छात्रेषु रुच्युत्पादनाय मुख्यतया अध्यापकानां नियुक्तिः, रोजगारः च सुदृढीकरणीयः इति अत्यन्तम् आवश्यकं वर्तते। शोभनं प्रतिपादितं भवद्भिः। अत्र मधुसूदन वर्य, भवता बौद्धिक सम्भाषणेन अस्माकं श्रोतॄणां च ज्ञानवर्धनं कृतम्। एतदर्थं भवते भूरि भूरि धन्यवादाः। भवते युवकवये आकाशवाणी दलाय चापि मम भूरिशः धन्यवादाः सन्तु। एधतां संस्कृतं, विजयतां भारतम्। धन्यवादाः। धन्यवादः भवते। संस्कृतानुरागिणः मे प्रियाः श्रोतारः, देशस्य परिचयः संस्कृतभाषयैव विद्यते। तर्हि संस्कृतभाषामवलम्ब्य अनेके कार्यक्रमाः, संगोष्ठ्याः, कार्यशालाश्च देशे प्रचल्यन्त्येव। संस्कृत दिग्दर्शन प्रभागेऽस्मिन् भवन्तः सर्वे शृण्वन्तु। यः जवीयगत्या कथयति अस्माकं सहयोगिनी। दिल्ल्याः अखिल भारतीय संस्कृत साहित्य सम्मेलनस्य आयोजनम् अस्य मासस्य 2 दिनाङ्के जातम्। अस्मिन् सम्मेलने अनेकेभ्यः कविभ्यः अनेके पुरस्काराः अपि प्रदत्ताः। गत शुक्रवासरे दिल्ल्यां सरगंगाराम चिकित्सालय मार्गस्थे बालभारती पब्लिक स्कूल इत्याख्ये प्रशासनेतर विद्यालये 3 दिवसीय राष्ट्रिय संस्कृतोत्सव प्रदर्शन्याः भव्यम् उद्घाटनं सञ्जातम्। अग्रिमवर्षस्य फरवरी मासस्य 2, 3, 4 च दिनाङ्के कन्याकुमारी प्रदेशस्य विवेकानन्द केन्द्रस्य, केरलस्य महात्मा गान्धी विश्वविद्यालयस्य, हिमाचल प्रदेशस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य च संयुक्त तत्त्वावधाने 7वी अन्ताराष्ट्रिय योग संगोष्ठी योग शास्त्र संगमम् इति समायोज्यते। उचितं प्रतिपादितं। धन्यवादाः। ज्ञानरूपी लता सादृश्यां बालवल्लरी इत्यस्यां
सर्वेभ्यः बालेभ्यः कथायाः प्रहेलिकायाः कस्यचिदपि उल्लेखो भवति। तावत् कथां श्रावयति अस्माकं सहयोगिनी साधना शर्मा। बालाः, अद्य अहम् एकां कथां श्रावयामि। कथायाः शीर्षकः अस्ति साधूनां जीवनम्। गङ्गातीरे एकः साधुः आसीत्। सः बहु उपकारी आसीत्। सः सर्वेषाम् उपकारं करोति स्म। एकस्मिन् दिने सः गङ्गानद्यां स्नानं कर्तुं गतवान्। नदीप्रवाहे एकः वृश्चिकः आगतः। साधुः वृश्चिकं दृष्टवान्, तं हस्तेन गृहीतवान्, तीरे स्थापयितुं प्रयत्नं कृतवान्, किन्तु सः साधोः हस्तम् अदशत्। साधुः तं त्यक्तवान्। वृश्चिकः जले अपतत्। पुनः साधुः वृश्चिकं हस्ते गृहीत्वा तीरे स्थापयितुं प्रयत्नं कृतवान्। पुनः वृश्चिकः हस्तम् अदशत्। एवम् अनेकवारं साधुः वृश्चिकं गृहीतवान्, वृश्चिकः अपि अदशत्। नदीतीरे एकः पुरुषः आसीत्। सः उक्तवान्, महाराज, अयं वृश्चिकः दुष्टः। सः पुनः पुनः दशति। भवान् किमर्थं तं हस्ते वृथा स्थापयति? वृश्चिकं त्यजतु। साधुः उक्तवान्, वृश्चिकः क्षुद्रः जन्तुः। दशनं तस्य स्वभावः। सोऽपि स्वस्य स्वभावं न त्यजति। अहं तु मनुष्यः। अहं मम परोपकार स्वभावं कथं त्यजामि? अतएव उच्यते, यः सर्वेषाम् उपकारं करोति स एव साधुः। धन्यवादाः ज्ञानप्रदानाय भवत्यै। श्रोतारः, भारतं स्वीय एकतायै ज्ञायते। विभिन्नासु भाषासु संस्कृतिषु निरतमेव एकतां यथैव प्रस्थापयति राष्ट्रमिदम्। एकतायाः अंशरूपमिदम् एक भारत श्रेष्ठ भारतम् इत्यस्य अनुभागस्य अन्तर्गतम् दुगोच्चरी भवति। विभिन्नासु भाषासु पञ्चवाक्यानि कथयति कार्यक्रमस्य सहयोगिनी मुदिता वेतालः। प्रथमं वाक्यमस्ति, ऋग्वेदः जगतः प्राचीनतमः ग्रंथः विद्यते। पहला वाक्य है, ऋग्वेद विश्व का सबसे प्राचीनतम ग्रंथ है। बंगाली में ऋग्वेद विश्वेर प्राचीनतम ग्रंथो। द्वितीयं वाक्यमस्ति, ऋग्वेदस्य विभाजनं द्विधा प्राप्यते। दूसरा वाक्य है, ऋग्वेद का विभाजन दो रूपों में प्राप्त होता है। बंगाली में ऋग्वेद दूटी रूपे विभक्तो। तृतीयं वाक्यमस्ति, मंडलक्रमे अथ च अष्टकक्रमे ऋग्वेदः प्राप्यते। तीसरा वाक्य है, मंडल क्रम और अष्टक क्रम में ऋग्वेद प्राप्त होता है। बंगाली में मोंडल क्रमे और अष्टक क्रमे ऋग्वेद प्राप्तो। चतुर्थं वाक्यमस्ति, मंडल क्रमे 10 मंडलानि प्राप्यन्ते। चौथा वाक्य है, मंडल क्रम में 10 मंडल प्राप्त होते हैं। बंगाली में मोंडल क्रमे 2 मोंडल प्राप्तो। पंचमं वाक्यमस्ति, अष्टक क्रमे 8 अष्टकाः प्राप्यन्ते। पांचवा वाक्य है, अष्टक क्रम में 8 अष्टक प्राप्त होते हैं। बंगाली में ओष्टक क्रमे 8 ओष्टक प्राप्तो। धन्यवादाः। प्रियाः श्रोतारः, भवतां समेषां प्रतिपुष्टिप्रक्रिया अस्मभ्यं सर्वदा प्रेरणादायका भवति। एतदर्थं भवन्तः कार्यक्रमसम्बद्धाः स्वीय प्रतिक्रियाः अस्माकं ईमेल सङ्केते प्रेषयन्तु। ईमेल सङ्केतो वर्तते sanskritsaप्ताहिकी@gmail.com इति। साम्प्रतं भित्तौ स्थापिता घटिका सूचयति गमनवेलाम्। आगामी सप्ताहे नवीनम् अङ्कम् आदाय उपस्थिताः भविष्यामः। सम्प्रति अनुज्ञापयन्तु भवन्तः। सर्वेभ्यः सादरम् अभिवादनम्। नमो नमः। जयतु संस्कृतम्, जयतु भारतम्।